तत् दर्शितं स च मूलाधारादिप्रतिपादन सापेक्षतया देहोत्पत्ति प्रकारेपि दर्शित अपि एकस्तु संकल्प विकल्प और मनन अध्यवसाय इत्यादि रूपेण भवति। अपरः अस्य अपि नाम संप्रदायभेदेन तत्र मूलाधारादि प्रतिपादन सापेक्षतया देहोत्पत्ति प्रकारे अपि तस्य आविर्भाव प्रकारः दर्शितः। सुप्रतिपदः स्यादित्यभिप्रायः। किंच परदेवतायाः स्व अविद्यया एव देहित्वमपि दर्शयितव्यम्। तो परदेवतायाः चिन्मात्रायाः संविदाकारायाः यत् देहित्वं देहित्वं नाम जडत्वादि संयोगः तत् कथं भवति? स्व अविद्यया एव। अत्रैव लिखितं भवि अविद्या त्वं विद्या त्वमसि समया त्वं समयिनी। विद्या भी भगवती एव अविद्या भी भगवती एव। स्व अविद्यायाः कार्यभूतं देहादीनां बाधाय सा विद्यात्मिका वर्तते। स्व अविद्या एव देहित्वम् इत्यपि दर्शयितव्यम्। तथा यतो वक्षति आचार्यः क्रमवृद्धौ परम ज्योतिकला क्षेत्रज्ञतां यात्। अस्य पठ्यताम्, अस्य विवरणं पठ्यताम्। तथा बहुना किं परम पुंस इत्यादिना। तदनुक्तौ तु अथ व्यवस्थिते तु एवमस्य शक्तित्वं विश्यत इत्यादि अनुपत्तिः। क्रमवृद्धौ परम ज्योतिष्कला क्षेत्रज्ञतां यात्। आ बहुना किं परम पुंस इत्यादि तदनुक्तो तु अथ व्यवस्थिते व्यवस्थिते त्वे वमस्य शक्तित्व बहुधा केवलं मूलं पठ्यते। अथ व्यवस्थिते तु एवमस्य शक्तित्वं विश्यत इत्यादि अनुपत्तिः। यदि न उच्यते सविद्या देहित्वम् इति और क्रमश्रेष्ठो परम ज्योतिष्कला क्षेत्रज्ञता भावं प्राप्नोति इति यदि न उच्यते तो तर्हि किं भविष्यति? एवं अस्य शक्तित्वं विश्यत इत्यादि अनुपत्तिः। अस्य अस्य नाम नादस्य शब्दब्रह्मणः शक्तित्वं विश्यत, शक्तित्वं भवति, शक्तित्वं विश्यत इत्यत्र अनुपत्तिः स्यात्। अत एवं वक्तव्यं यत् क्रमवृद्धौ परम ज्योतिष्कला क्षेत्रज्ञतां प्राप्नोति। देवता परदेवतायाः स्व अविद्यया एव देहित्वम् अपि अत्र भवति, स्वयं तु न भवति। किंच स्थावरादिदेहेषु अपि स्यात् शब्दब्रह्माभिव्यक्तिरिति सर्वजातिकथनं। सर्वत्र ओम इत्यन्तरनदति नियतं यः प्रतिप्राणिशब्दो वाणी यस्मात् प्रसरति तरा शब्दतनमात्रगर्भः प्राणापानौ वहति च समौ यो मिथो ग्राससक्तो देहस्थन्तं तपस्सवनि परमादित्यमाद्यं प्रवद्ये। तत्र भवति सर्वादौ सर्वेषां केवलं मनुष्याणां द्विजातीनां संस्कृतानाम् एव अंतःकरणेषु नादात्मना संसर्पति इति नहि। सर्वेषां स्थावरादिदेहेषु अपि स्थावर वृक्षादिषु अपि जीवः भवति न वा? छान्दोग्यरीत्या तत्रापि जीवः भवति, वृक्षादिषु जीवः भवति। वृक्षादिरूपेण पितरः तिष्ठन्ति तर्हि एव अमायां वृक्ष दन्तधावनं इदमकाष्ठच्छेदनं न क्रियते। तद्दिनं तत्र पितॄणां निवासः भवति। चैतन्येषु स्थावरेषु स्थावरादिदेहेषु अपि स्यात् शब्दब्रह्माभिव्यक्तिः इति सर्वजातिकथनं। परदेवता स्वरूप अनधिगमे पर्यायेण सर्वजात्यापत्तिः। यदि यावत् परदेवतायाः सर्वव्यापकं नाधिगम्यते तावत् सर्वव्यापकत्वं न सिद्ध्यति। सर्वजात्यापत्तिः। ये सर्वजात्यापत्तिः स्थावरादिषु स्थावरा ब्रह्मस्तम्भपर्यन्तेषु शब्दब्रह्मात्मना अस्य परदेवतायाः व्याप्तिम् अपेक्ष एवम् उक्तम्। वैराग्योत्पादनार्थं च गर्भावस्था कथनम् अप्येतदर्थं वक्ष्यति च उक्तमपि गर्भवासम् इत्यादि।
तत्र गर्भवासस्य अनया रीत्या बहु विस्तीर्णं विवेचनं वर्तते तत् अस्माभिः अधीतमेव मूले कालनुन्नायाम् इति च पठ्यताम् चतुश्चत्वात् ज्ञानन्नायं गुणान्तः करणात्मै देहश्चतुर्विधो ज्ञेयो जन्तोरुत्पत्तिभेदता ओद्भिः चतुर्थस्तु च राजा उद्भिद्य भूमिं निर्गच्छ अत्योद्भिदा स्थावरस्तु स स्थावरत्वमपि तेषाम् अस्तीति अतो विशिन् अष्टि स्कन्देति तेषां पृथिव्याश्रयत्वेन केवल पृथिव्यात्मत्वशङ्कां व्यावर्तयति पंचेति यद्यपि क्षमामधिष्ठाय जायते तथापि रसादिदर्शनात् पंचभूतात्मकत्वमेवेत्यर्थः अम्बादीनाम् एकैकाभावे अदर्शनाद् अवादीनाम् प्रधानादीनाम् एकैक अभावे अदर्शनाद् प्रधानेभ्यो भूतेभ्य एव स्वेदजोत्पत्तिरित्याह अम्बणिति चतुर्विंशति इत्युपलक्षणं सर्वतत्त्वानां संभव शब्दार्थः अम् वर्तते अभो पाण्डुलिप्यां तु स्पष्ट अम्बविति अच्छा अम्बु जलम् अम्बो अपि जलम् एव भवति अम्बो जल अपां पर्यायः एवं मूले कालनुन्नायाम् इति कालनुन्नाय अत्र नुद् प्रेरणार्थक धातुः वर्तते निष्ठायां नुन्नं तया कालनुन्नायाम् ईश्वरस्य अशेषकार्यनिष्ठतया प्रेरणम् उक्तम् गुणान्तःकरणात्मना इति समष्टिव्यष्टिग्रहणम् गुण अंतःकरण गुणानां सत्वरजतमः और अंतःकरण इति तृतीय पक्षे मनोबुद्धि अहंकारः अंतःकरण चतुष्टय पक्षे मनोबुद्धि चित्त अहंकारः समष्टि व्यष्टि ग्रहणम् सर्वतत्त्वात्मकत्वोपलक्षणार्थम् अत्र करणात्मनः प्रतिविज्ञा हृदय रीत्या तु गुणानां मनोबुद्धि अहंकाराणां सत्वरज तमपरत्वं वर्तते तो येषामपि व्यष्टि अंतःकरण दिशा केवलं मनोबुद्धि अहंकाराः अंतःकरण तृतीयम् और समष्टि दृष्ट्या अंतःकरण चतुष्टय तत्र गुणानां त्रिगुणानाम् अत्र उल्लेखः वर्तते सर्वतत्त्वात्मकत्वोपलक्षणार्थम् इति समष्टितत्त्वानां सर्वेषां ग्रहणम् अत्र षट्त्रिंशत् तत्त्वानाम् ऊहा प्रपञ्चसारतन्त्रे न भवति अत्र केवलं चतुर्विंशतित्वानामेव ग्रहणं भवति येषामत्र ललितासहस्रनामादौ ये किं वर्तते ब्रह्माण्डपुराणादौ अपि पञ्चविंशतितत्त्वानि एव स्वीकृतानि तो मन्ये विद्यातत्त्व शिवतत्त्व तत्त्वं विशेषतया दीक्षितानां कृते एव भवति अन्येषां कृते तु गायत्री यद्वा गायत्री वर्णयोगेन तत्त्वयोगेन वा गायत्र्याः चतुर्विंशति अक्षराणां व्यपेक्षया चतुर्विंशति पञ्चविंशति वा तत्त्वानि स्वीकृतानि सन्ति सत्यम् इति चोपस्कारः तथा देहादिकरणे सप्तमी मूले अम्बु योनीति योनिभिः योनिर्भूमिः अदर्शनात् इति छेदः स्वेदिजोतपत्तेरिति शेषः तो प्रकृति ये अत्र कालनुन्नायाम् ईश्वरस्य अशेषकार्यनिष्ठतया प्रेरणम् उक्तम् ईश्वरस्य तत्र नुद् प्रेरणार्थक धातुः वर्तते प्रेरणा भवति यत्र स्वयं कालेन स्वतः ईश्वरेण किमपि न क्रियते ईश्वरस्य तत्र कर्तव्यता इत्यनेन ऐश्वर्ये बाधा आयास्यति अतएव ईश्वरेण प्रेरिता प्रकृतिः एतान् तत्त्वान् स्वस्वव्यापारे नियोजयति तेन तया प्रक्रियया अम्बुयोनिः अर्थात् स्वेदजा उद्भिजाः और जरायुजाः और अन्ये के सन्ति अंडजाः स्वेदजा उद्भिजा जरायुजाः इति चतुर्विधेषु योनिषु तत्र किं भवति तेषाम् उद्भवः भवति
चतुर्विधयोनीनां पंचसु अपि भूवद्वन्यां खेदो भेदः स्त्रीवल्मीककारिणां क्षणभङ्गुराः स्वल्पकाले नैव विनश्वराः शुक्रशोणितसम्पुटादि इति अर्थात् ऋग्वादी अर्थात् मिथुनसम्प्रयोगजातात् इति लप्यते कालेन भिन्नात् इति कालेन भिन्नात् तत्र नुद ये वेदनार्थम् अपि भवति नुन्नसाराः ये नुद धातुः भेदेपि अर्थे वर्तते भेदने अर्थेपि वर्तते और नुन्न नाम अस्मिन् अर्थेपि वर्तते अपनोदने नुन्न नाम नाशेपि वर्तते कालेन भिन्नात् कालोऽपि द्विविध एव प्रक्रमिष्यति इति सद्यश्चरणमुक्तं संभाव्ये कालः अत्र द्विप्रकारः एकस्तु भवति गुणः द्विप्रकारः कालः कः एकस्तु कालः भवति युक्तः मूर्तश्च कालः और अपरः कालः परकालश्च द्विविध अपरः कालः भवति गुणः गुणात्मकः और तोत्र पर तत्र मतान्तरे भवति अपरः कालस्य द्वैविध्यम् अत्र कालः परकालः अपरकालश्च कालोऽपि द्विविध एव प्रक्रिमिष्यति इति सद्यश्चरणमुक्तं संभावनायाः प्रायेण एवमिति सूचितं वयोभेदाः पक्षिभेदाः मूले ग्राम्यात् क्रियातो वा श्रुतिः ततः सम्भवो यस्य इति समासः ग्राम्यातः क्रियातः ग्राम्यक्रिया भवति ये प्रजननादिभिः येषाम् उद्भवः भवति येभ्यः येषां सम्भवः ते भवन्ति ग्राम्ये पुरुषसूक्तेपि पठ्यते ग्राम्याश्चारण्याश्च ये तत्र ग्राम्यानां ग्राम्यातः क्रियातः ग्राम्यक्रियातः येषाम् उद्भवः पुंस्त्रियो संप्रयोगो ग्राम्यक्रिया श्रुतिः तदा शुक्रशोणतयोः श्रवणं सर्वतत्त्वानम् इति पुरुषतत्त्वाभिप्रायं यद्वा शैववैष्णवादितत्त्वाभिप्रायं मूले अच्छा इदानीं पठ्यतां 170तमः जी स्वामी स्वस्थानात् चतुर्विधा शुक्रात् बिन्दुमादाय मारुता गर्भाशयं प्रविशति यदा तुल्यं तदा परः आर्तवात् परमं बीजम् आदाय स्याश्च मूलता यदा गर्भाशयं नेष्यत् यथ सम्मिश्रयेन् मरुत् मायीयं नाम योषोत्थं पुरुषं कार्मुकं मलम् आणवं नाम संयुक्तं मिलितं तन्मलद्वयम् योषोत्थं रक्तं त्वग् असृग मास कारणत्वेन निस्सारेऽपि शरीरे सारबुद्धिजनकत्वां मायीयं पौरुषं शुक्रम् अस्त्यादिकारणत्वेन दार्ढ्यहेतुत्वात् देहस्थ व्यापारक्षमत्वकर्मिति कार्मुकं कर्म संस्कृतत्वात् कार्मिकं कर्म जी कार्मिकं कर्म भवति मिलित मनुष्य अनुत्व हेतुत्वात् आणवं संयुक्तयोरपि परस्परम् एकत्वम् अप्राप्तयो नानुशय्य अणुत्व हेतुत्वम् इति संयुक्ता मिलित मित्युक्ता तो अत्र योषितुं संप्रयोगेन यथा उत्पत्तिर्भवति रजवीर्य संयोगेन तत्र मलद्वयोः अपि तत्र उत्पत्तिर्भवति तो मलद्वयः एकं ये भवति मायीयं नाम योषोत्थम् इति मलम् इति सम्पद्यते अर्थात् योषोत्थं मातुः सकाशात् मायीयं मलं मायाति त्वगादीनां स्वदेहत्वेन स्वात्मतयाभिमाने माया एव प्रधानं निमित्तम् इति तत् कारणं रक्तस्य मायीयत्वम् और शुक्लस्य कार्मणत्वम् तो मायीयमलस्य
कर्मणमलस्य च संयोगेन भवति जीवस्य शरीरादीनाम् उत्पत्तिः। मज्जादीनाम् एवाविधाने कर्मैव प्रधानं निमित्तम् इति तत्कारणस्य शुक्रस्य कारवत्वम्। रजसि योषित् प्रधानं मायीयं पुं प्रधानं शुक्रात्मकं कर्मणं मलम्। तयोरुभयोरपि एवमविधाने स्वरूपस्य परिचिन्नत्वमेव प्रधानं निमित्तम् इति तदैक्यस्य आणवत्वम्। उभयोः मायीय कर्मणयोः संयोगेन भवति आणवं मलम् आणवत्वम्। नामपदेन आगमप्रसिद्धिरुक्ता। यद्वा एकः पर्यायः। यद्वा प्रकृतिरेव स्त्री यदुक्तम् अङ्गनासु विशिष्यत। यदि प्रकृतिः सर्वव्यापिका भवति, प्रकृतिः सर्वं व्याप्नोति, किन्तु योषिदादिषु प्रकृतिरेव यद्वा प्रकृतिरेव स्त्री अङ्गनासु विशिष्यत। सैवं रूपं प्रयुयुक्षायां माया भवति। संप्रयुयुक्षायां सा एव योषित स्त्री माया भवति। तदुत्थत्वात् मायेयम्। अतएव स्त्री एव माया संप्रयुयुक्षायाम्। इदानीं संप्रयुयुक्षति, संप्रयोगे इच्छा भवति यस्याः, तदानीं सा एव योषित माया इति पदवाच्या भवति। और तस्यां यन्मयम् उत्पद्यते तस्य नाम मायेयम्। तद्वद् पुरुष एव पुमान् सोऽपि प्रयुयुक्षायां कर्तृतया भोक्तृतया च कर्ममयः। तदुत्थत्वात् कर्मणम् इति वा। यस्तु जनिष्यते स प्रागवस्थायां परपुरुषे लीनः सन्नस्यां दशायाम् अविद्यात् बोधात् अत्यंत परिचिन्नत्वेन अणुरिति और तद्भवः आणवः। तो ये यद्वा नाम अस्यैव योषित पुरुष और वयोः संयोगात्मकं मायेयं कर्मणम् आणवं मलं कीदृशं भवति इत्यत्र परिभाषितम्। यस्तु जनिष्यते प्रागवस्थायां परपुरुषे लीनः सन् अस्यां दशायाम् अविद्यात् बोधात् अत्यंत परिचिन्नत्वेन अणुः। अणुः नाम अत्यंत परिचिन्नं सूक्ष्मम्। तत्प्रयुक्तत्वात् तवो हि उभयोगस्य आणवत्वम् इति अभिप्रायान्तरम् वा। अस्य को अभिप्रायः? योषोक्तं रक्तमित्यादिना फलद्वारेह मायीयत्वादिकम् उक्तम् इति भेदः। तत्र फलद्वारेणैव मायीयत्वम् इत्यादिकम् उक्तम्। अनुशयी अणुत्वहेतुत्वात्। अणुत्वम् अनुशेरते मायीयत्वं तत् फलद्वारेण। तो मायाद् विलक्षणं स्व उपायम् अनुशीते सो अनुशयो जनिष्यमानो जीवः। तस्य आणवत्वप्रतीतिः शरीर निबन्धनेन इति हेतुरुक्तः। जीवः वस्तुतः एतद्दिनं ये अस्मिन्नागतः शिवार्कमणि श्रीकण्ठभाष्ये तत्र उपनिषद्वाक्यमुदाहृतम् आसीत्। अणोरणीयान् महतो मह्यान् अणुर्वा व्रियत वा कृशः वा स्थूलः वा इति विशिंशितुं न शक्यते। तस्य अणुत्वप्रतीतिः शरीरनिबन्धनेन इति। चैत्रं विवेक्ष तत्र अर्भकौकत्वात् इति तत्र स्वहृदये मुष्टिपरिमिते हृदये निवसति जीवः। तो तत्र भवति अणुः और तस्मिन्नेव जीवज्योतिषि सर्वं निवसति। अतः भवति महीयान् अणोरणीयान् महतो महीयान्। तो एवं तस्य अणुत्वप्रतीतिः शरीरनिबन्धनेन इति हेतुरुक्तः। मायेयत्वादि प्रतिपादनस्य वैराग्यार्थत्वात् तदुचिततया शुक्लादीनां मलव्यपशेषः। तो शुक्ल शोणित इत्यादिषु मल इति मलत्वं कथम् आरोप्यते? वैराग्यार्थं। देहादिषु तत्र देहेस्ति किं वर्तते? भक्तिं भजस्व। श्रीमद्भागवते किं वर्तते? अस्य आत्मदेवस्य
आत्मदेवं प्रति गोकर्णस्य उपदेशः। देहे सत्यमान्तरुदरेऽभिमतिं त्यजत्वं जाया सुतादिषु सदा ममतां विमुञ्च पश्यानि संजगदिदं क्षणभङ्गुनिष्ठं वैराग्यराग रागरसिको भवभक्तिनिष्ठः, वैराग्यरागरसिको भवभक्तिनिष्ठः। तो देहे ममतां त्यजत्वं, तत्र ममतादि परित्यागार्थम् एव अत्र ये स्त्रीपुं प्रयोग प्रसक्तं शरीरं तस्य च आणव तस्य च मायीय कर्मण आणवमल संपर्कः प्रतिपादितो। मायीयत्वादि प्रतिपादनस्य वैराग्यार्थत्वात् तदुपचिततया शुक्लादीनां मलत्व व्यपदेशः शनैः शनैः पूरयिष्यते, सावशेषः किमपि न स्थापनीयम्। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। किञ्चित् PDF अत्र प्रयुज्यताम्। तिवारकमणिदि अय्यस्य ब्रह्मसूत्रस्य आनन्दमयो अभ्यासात्। अत्र किं भवति अस्य ग्रन्थसन्दर्भः शिवमणिजी निर्गतः। अस्मि अस्मि स्वामिचरणः। अच्छा, आनन्दमयोऽभ्यासात्। ये आनन्दमयाधिकरणे कति सूत्राणि सन्ति? आनन्दमयाधिकरणे 1 2 3 4 5 6 7 8 9 सूत्राणि सन्ति। जी स्वामिचरणः। आनन्दमयोऽभ्यासात् विकारशब्दानि इति चेत् न इति आनन्दमयाधिकरणम्। तद्धेतु व्यपदेशाच्च मान्त्रवर्णिकमेव च गीयते नेतरोनुपपत्तेः व्यपदेशाच्च कामाच्च नानुमानापेक्षा अस्मिन्नस्य च तद्योगं शास्ति अनन्तस्तद्धर्मोपदेशात्। तस्य पौर्वापर्यसङ्गतिः अथ आनन्दमयाधिकरणम् इह ब्रह्मलक्षणस्य जगत्कारणस्य शास्त्रैकसमधिगम्यस्य पठ्यताम्। शास्त्रैकसमधिगम्यस्य शास्त्रैकसमधिगम्यस्य तान्त्रिके प्रधाने अतिव्याप्तिम् आशङ्क्य चेतनत्वादिहेतुना यथा तस्मिन् अतिव्याप्तिर्न भवति तथा निरूपितम्। अचेतने प्रधाने इव चेतनेऽपि जीवे तन्नातिव्याप्तम् इति वक्तुम् अधिकरणान्तरम् आरभ्यते। आनन्दमयोऽभ्यासात्। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इत्यारभ्य तस्माद्वा एतस्माद्विज्ञानमया तन्यून्यतरात्मा आनन्दमयः इति कश्चिद् आकाशादिसकलभूतकारणत्वेन अन्नमयादिकोश कञ्चुकान्तर्निगूढ आत्मा आनन्दमय ब्रह्म एव आत्मा आत्मा आनन्दमय इति आनन्दवल्याम् आमनायते। आम्नायते। जी तत्र आनन्दमय आत्मा जीवो वा परमेश्वरो वा इति सन्देहः। जी जीव इति पूर्वपक्षः तद्धर्माणां फलं माक। हि पृथिव्याः औषधिभ्योन्नमन्नात् पुरुषः इत्यादिना 5 अवयवं शरीरादिकं निरूप्यते। तत्र
अन्नमय अत्र अन्नमयः इति शरीरं, प्राणमयः तदन्तरवर्ती प्राणः, मनोमयः इति तदन्तरवर्ती मनः, विज्ञानमयः इति तदन्तरवर्तिनी बुद्धिः, आनन्दमयः इति सर्वेषाम् अन्नमयादीनाम् आश्रयो जीव एव अन्नादीनां शिरप्रभृतिकल्पना समुपासना। शिरप्रभृतिव तत्र आनन्दमयादि किं वर्तते आनन्दमय अन्योन्यतरात्मा आनंदमय। तत्र तैत्तिरीय इति समन्वयेन ब्रह्मपुच्छं प्रतिष्ठा इत्यादि रीत्या आनन्दमय कोशे तो आनन्दमयः जीवः इति पूर्वपक्षः और जीवः इति पूर्वपक्षः और अन्नादीनां ब्रह्मत्वेन उपासनात् ब्रह्म एव इति उत्तरपक्षः सिद्धान्तः। जी। अन्नादिना ब्रह्मत्वेन उपासना तद अन्नादि समृद्धि फलम युक्तम। पूर्वाधिकरणे तद्विद्यालम्बन प्रधान कारणस्पशंका निराकरणेन पूर्वाधिकरणे इक्षत्यादिकरणे जी स्वामिचरणः। अस्य पूर्वाधिकरणे सद्विद्यावलम्बन प्रधान कारणत्वशंका निराकरणेन प्रधाने ब्रह्मलक्षणस्य अतिव्याप्तिः निरस्ता। तथैव आनन्दवल्ली अवलंबन जीव कारणत्वशंका निराकरणेन जीवे तस्य अतिव्याप्ति इह निरस्य। जीवेपि तत्र पुरा पूर्वपक्षः आसीत् ब्रह्मपर्यन्तता अनेन न सिद्ध्यति। तत् ब्रह्मपर्यन्तता यन्न सिद्ध्यति जीवपरिमितं यद्भवति तत्पूर्वपक्षः पूर्वमेव निराकृतम्। किन्तु अत्र जीवे तस्य अतिव्याप्ति इह निरस्यत इति दृष्टान्तसङ्गत्या उत्तराधिकरणम् अवतारयति इह। शास्त्रैकसमधिगम्यस्य तान्त्रिके प्रधाने अतिव्याप्तिम् आशङ्क्य। ये तान्त्रिके प्रधाने तान्त्रिके इति किं तान्त्रिक इति पदेन साङ्ख्यानाम् अत्र उल्लेखः वर्तते अन्यत् किमपि वा? न ज्ञायते स्वामिचरणः। तान्त्रिका संख्या एव जी स्वामिचरणः। प्रधानकारणवादः साङ्ख्यानां नैयायिकानां च पक्षः। जी। तथैव आनन्दवल्यवलम्बनजीवकारणत्वशङ्का निराकरणेन जीवे तस्य अतिव्याप्तिः ब्रह्मलक्षणस्य जीवे अतिव्याप्तिः इह निरस्यत। दृष्टान्तसङ्गत्य उत्तराधिकरणम् अवतारयति इह इति आनन्दमयो ध्यासात्। तस्माद्वा एतस्माद् विज्ञानमयात् अन्यो अन्यतर आत्मानन्दमय इति आनन्दमय आम्नायते। तस्य जीवत्वेपि न तत्र ब्रह्मलक्षणस्य अतिव्याप्तिः। तस्मिन् कारणत्वाश्रयात् आत्मन आकाश इत्यादिना प्राग्वर्णितस्य कारणावस्था कारणत्वस्य अन्नमयादिषु पर्यवसाना सम्भवात् उत्तरोत्तरात्मान्तर प्रतिपादनात् तत्र पर्यवसाने आनन्दमय प्रतिपादनानन्तरम् अपि ब्रह्मपुच्छं प्रतिष्ठा इति ततो अन्यस्य तत्प्रतिष्ठारूपस्य ब्रह्मणा प्रतिपादनेन तत्रापि पर्यवसानयोगात् इत्याशङ्का निराकरणार्थं पूर्वपक्ष सिद्धांत साधारणम् आनन्दमयी प्राग्वर्णित कारणत्व पर्यवसानं दर्शयितुं तस्माद् वा एतस्माद् आत्मन इत्यादि निगूढ आत्मा इत्यन्तम्। श्रोणम् जी स्वामिचरणः। जीवे अतिव्याप्ति स्वामिचरणः ब्रह्मलक्षणस्य अतिव्याप्तिः ब्रह्मलक्षणस्य सदादि विशिष्टस्य ब्रह्मणः तदेव शून्यब्रह्मग्रन्थासीत् तत्र सदादिलक्षणस्य और स्वम् इति पदस्य जी स्वामिचरणः। सदंशस्य स्वमंशस्य
ब्रह्मणि लक्षणस्य अतिव्याप्तिः यत् यत् पूर्ववादिना यत् क्षिप्तं सा निरस्ता तदनन्तरं जीवे तस्य अतिव्याप्तिः इदानीं निरस्यते ब्रह्मलक्षणस्य अतिव्याप्तिः अतिव्याप्तिः ब्रह्मलक्षणे जीवलक्षणानि ब्रह्मलक्षणानि जीवे न घटन्ति इति अतिव्याप्तिः अत्र निरस्यते तस्मात् वा इतः अग्रे तत्र अयम् आशयः उपक्रमे तावद् आकाशादि सर्वप्रपञ्चकारणत्वेन आत्मोपन्यस्तः तन्निर्धारणार्थं सवा एष पुरुषो अन्नरसमय इत्यादि तत्र न तावत् स आत्मा अन्नमय इति उक्तम् अन्नमयस्य आकाशादिक्रमेण तत्सृष्टौ अन्नविकारार्थत्वप्रतिपादनात् तस्माद्वा एतस्माद् अन्नरसमयात् अन्योन्यतर आत्मा प्राणमयः इति तदाभ्यन्तरात्म आत्मान्तरवर्णनाच्च अतएव न प्राणमयो मनोमयो विज्ञानमयो वा तत्तद् आभ्यन्तर आत्मान्तरवर्णनादेव अतः स्थूलारूपं तत्तत् अभ्यन्तर आत्मा अंतरवर्णनादेव ये किं लिखित ततः अंतरो आत्मा तत्र किं विज्ञानमयात् जी अंतर आत्मा तस्मात् एतस् अंतरात्मा इति अन्यो अंतरात्मा आनंदमयः विज्ञानमयात् अन्यत् अन्यो अंतर आत्मा आनंदमयः अन्योन्यतर आत्मा अन्योन्यतर नहीं अन्यतरः अन्यतरत्वम् अपि अन्यो अंतरात्मा अन्यः एकं पदम् अंतरः अभ्यन्तर विज्ञानमयात् अन्तः जी ये कोशात् अभ्यन्तरे अन्यत् कश्चित् कोशः भवति तद्वत् कोशकञ्चुकान्तर निगूढ आत्मा आनन्दमय जी तो अत्र तस्माद् वा अन्नमयस्य आकाशादिक्रमेण तत् सृष्टान्नविकारार्थत्वप्रतिपादनात् तस्माद् वा एतस्माद् अन्नरसमयात् पुरुषः सम्भूतः तत्र अन्यो अंतर आत्मा प्राणमयः इति तदारभ्य ये अन्यो अंतरात्मा अन्नमयात् अंतर आत्मा प्राणमयः इति तदारभ्य अंतरात्मा अंतरवर्णनात् च एकस्तु अंतरवर्णनात् तदारभ्य तत्र अन्नादिषु अपि ब्रह्मबुद्धिर्भवति आत्मबुद्धिर्भवति अत एव प्राणमयो मनोमयो विज्ञानमयो वा तत्तदाभ्यन्तरात्मान्तरवर्णनादेव अधस्थूलारुन्धति न्यायेन अन्नमयादिषु ये स्थूलारुन्धति न्यायः किम् स्थूलारुन्धति न्यायः भवति ये विवाहादौ दक्षिणीयानां विवाहपद्धत्यां वर्तते उत्तरभारते वर्तते किम् जीवेन्द्रमिश्रमहाभाग आज्ञा स्वामीपादा ये विवाहपद्धत्यां अरुन्धति दर्शनं क्रियते तस्य अंगत्वेन तत्मन्ये एतेषां दाक्षिणात्यानां लोकाचारः वर्तते अस्माकम् उत्तरभारते तु ध्रुवदर्शनं रात्रौ भवति मध्याह्ने दिवा सूर्यदर्शनं भवति इत्यादिकं आज्ञा तो कस्मिंश्चित् पद्धत्यां रात्रौ अरुन्धति दर्शनं क्रियते आज्ञा सम्पन्न अरुन्धति दर्शनं कमपि तारकं तत्र स्थूलं तावकं प्रदर्श्य आदौ तस्य सन्निकटं यः स्थूलतरः अपरः नक्षत्रः भवति अपरं नक्षत्रम् अरुन्धति भवति इति ज्ञाप्यते अस्याः स्थूलारुन्धति न्यायः तद्वत् अन्नमयादीन् ज्ञापयित्वा एभ्यः
अन्नमयादिभ्यः अपरः भवति आत्मा इति भवति अरुन्धती न्यायः। स्थूलारुन्धती न्याय इत्यपि अस्य क्वचित् नाम विद्यते। स्थूलारुन्धती न्याय, अरुन्धती न्याय। अतः स्थूलारुन्धती न्यायेन अन्नमयादिषु तत्तद्बुद्ध्यावतारक्रमेण आनन्दमये तद्बुद्धिं प्रतिष्ठापयितुम् अन्नमयादिविज्ञानमयान्तःकोशचतुष्टय वर्णनम् इति तन्निगूढः। आनन्दमयः सर्वप्रपञ्चकारणभूता आत्मा इति उक्तम्। आनन्दमयस्य मुख्यत्वपक्षे न च तदनन्तरं ब्रह्मपुच्छं प्रतिष्ठा इति ब्रह्मनिर्देशात् तस्य अपि अतिलङ्घनम् आशङ्कनीयम्। ब्रह्मणि आत्मशब्दश्रवणात् आत्मनिर्धारण आत्मनिर्धारणपर्यवसानस्य आत्मश्रुतिविषय एव उचितत्वात्। अत्र शङ्का क्रियते ब्रह्मपुच्छं प्रतिष्ठा इति इत्येतदनन्तरं तस्य एव एष शरीर आत्मा यः पूर्वस्य इति वाक्येन पूर्वस्य विज्ञानमयस्य तस्य च आनन्दमयस्य च एक आत्मा प्रतिपाद्यते। तस्यैष एव शरीर आत्मा यः पूर्वस्य इति वाक्येन पूर्वस्य विज्ञानमयस्य तस्य च आनन्दमयस्य च एक आत्मा प्रतिपाद्यते। स आत्मा प्रकृतं ब्रह्मैव पर्यवस्यति इति तस्य आत्मश्रुतिविषयत्वम् असिद्धम्। ये ननु इत्यस्मात् असिद्धं पर्यन्तं पूर्वपक्षः। न च तत्र षष्ट्योः समानाधिकरणेन तस्य पूर्वस्य विज्ञानमयस्य एष एव आत्मा य एष आनन्दमय इति तदर्थो अस्तु इति वाच्यम्। तत्र षष्ठी समानाधिकरण्यं षष्ठी समानाधिकरण्येन किं श्रुतिः किं वर्तते मूलं यः पूर्वस्य तस्य एष एव शारीर आत्मा यः पूर्वस्य इत्यत्र षष्ठी समानाधिकरणेन अधिकरण्येन तस्य पूर्वस्य विज्ञानमयस्य एव आत्मा एष आत्मा य एष आनन्दमयी तदर्थो अस्तु इति वाच्यम्। आत्मा इति तु अनेन तु आत्मा एव बहुविधा भविष्यन्ति। आनन्दमयम् आत्मानम् उपसङ्क्रम्य इत्यपि वर्तते येषां, किन्तु तत्र आत्मा इति गौणीरीत्या तत्र आत्मा इति व्यपदेशः वर्तते। यद् शब्दयुक्तौ अवान्तरवाक्यगतस्य पूर्वस्य इति पदस्य वाक्यान्तरान्वयकल्पनायाः व्युत्पत्तिनिरुद्धत्वात् स्यादेत एतावता आत्मश्रुतिविषयत्वम् असिद्धम्। तत्र वादिना एका शङ्का क्रियते। द्वितीया शङ्का न च तत्र षष्ठी समानाधिकरण्येन तत्र विज्ञानमयस्य तत्र अन्नमयस्य प्राणमयः आत्मा, प्राणमयस्य विज्ञानमय आत्मा, मनोमयः आत्मा, मनोमयस्य विज्ञानमय आत्मा इति तदर्थो अस्तु इति न वाच्यं। द्वितीया शङ्का भवति यत् शब्दयुक्तौ अवान्तरवाक्यान्तर्गतस्य पूर्वस्य इति पदस्य वाक्यान्तरानवयकल्पनया व्युत्पत्तिनिरुद्धत्वात्। वाक्यांतर एकस्मिन् यत् वाक्यं वर्तते किं तस्यैष एव शरीरात् यः तो तस्य वाक्यांतरे अन्वयः न भवति इति पूर्वपक्षः। व्युत्पत्तिनिरुद्धत्वात् वाक्यांतर अन्वयकल्पनायाः व्युत्पत्तिः निषिद्धा निरुद्धम्। अत एव अस्य न तु श्रुतिविषयत्वं सिद्धम् और न च आनन्दमय इति विज्ञानमयस्येष आत्मा य एष आनन्दमय इति तदर्थास्तु इत्यपि
न वाच्यं तत्र वादिना हेतुतत्वं व्युत्पत्तिनिरुद्धत्वात् पूर्वस्य विज्ञानमयस्य आनन्दमयातिरिक्तः कश्चिदात्मा न प्रसिद्धः। तो पूर्वस्य यदि आनन्दमयम् आरभ्य विचारः क्रियते तर्हि आनन्दमयस्य पूर्वम् आनन्दमयम् अपेक्ष्य पूर्वं विज्ञानमयः भवति। तो विज्ञानमयस्य आनन्दमयव्यतिरिक्तः कश्चिदात्मा न प्रसिद्धः। यः पूर्वस्य इति यमनुद्य यस्य आनन्दमयं प्रति आत्मत्वं विधीयेत। अतः प्रतीयमान अर्थानुपपत्तेः व्यवहितान्वयः कल्प्यत इति चेत् न, अत्र व्यवहितान्वयः अपि नास्ति और द्वितीयः वाक्यान्तरन्वय कल्पना अपि अत्र नास्ति। तस्य एष एव शारीर आत्मा यः पूर्वस्य इति प्राणमयादि पर्याय चतुष्टयेऽपि श्रूयते। प्राणमयादि पर्याय चतुष्टये प्राण अन्नमय प्राणमय मनोमय विज्ञानमय एषु अपि श्रूयते। तत्र प्राणमय पर्याये यः पूर्वस्य इत्यस्य यो अन्नमयस्य आत्मा इत्यर्थः स च अन्नमयस्य आत्मा प्रसिद्ध एव। तथा हि यद्यपि स वा एष पुरुषो अन्नरसमयः इति वाक्येन कारणवाक्यगत तदेतत् शब्दोपादानवता अन्नरसमयः पुरुषः कारणवाक्यप्रतिपन्न आत्मा एव इत्युक्तः। बोलो जी स्वामी जी। किञ्चित् उपरि सार्यत। पूर्वस्य उत्तरोत्तर आत्मा एवं पूर्वपर्याय उपात्तं प्रति आत्मत्वेन विहितं तमनुद्य उत्तरोत्तरपर्याय उपात्तं प्रति आत्मत्वविदो न काचिद् अयुक्तिः इति आनन्दमय पर्यायगत तद्वाक्य पर्यालोचनया तस्य आनन्दमयात् अपि व्यतिरेकसिद्धौ सत्प्रतिष्ठा बोध ब्रह्मरूपता तया एव पर्यवसानं स्यात्। एवं अर्थवर्णन एव पंचानामपि अन्नमयादीनाम् एक एव सर्वांतर सर्वप्रतिष्ठाभूत आत्मा न तु पूर्वपूर्वस्य उत्तरोत्तर इति प्रतिपादनेन तस्य एष एव इति वाक्यानाम् अर्थवत्ता भवेत्। पूर्वपूर्वतरस्य उत्तरोत्तर आत्मा इत्यथर्वणे तु तस्यार्थस्य तस्माद् वा एतस्मादिति तत्तत् पर्याय प्रारंभ वाक्यैः एताव एव अवगतेः तेषां वैयर्थ्यम् एव स्यादिति चेत् उच्यते। अत्र शङ्का किं भवति? तेषां वैयर्थ्यम् एव स्यात्। व्यवहितान्वयपक्षः और अपरः ये समानाधिकरण्येन व्यवहितान्वय पक्षः और अवाक्यांतरगत अवांतर वाक्यांतरन्वय कल्पना इति पक्षद्वयं निरस्य तदनन्तरं तेन वाक्येन तस्य प्राणमेति भवतः किञ्चित् उपरि क्रियते। पूर्वस्य उत्तरोत्तर आत्मा इत्यथर्वणे तु अर्थस्य तस्माद् वा एतस्मादिति तात्पर्य तत्तत् पर्याय प्रारम्भवाक्यैरेव अवगतेः तेषां वैयर्थ्यम् एव स्यात्। पूर्वस्य उत्तरोत्तर आत्मा इति इत्यर्थवर्णने तु तस्य अर्थस्य तस्माद् वा एतस्माद् आत्मनि एव नानात्वं तत्र भविष्यति। तो ये आत्मनि नानात्वम् इच्छन्ति तेषां मतेपि तत्र वैयर्थ्यं स्यात्। प्रारम्भवाक्यैरेव अवगतेः तेषां वैयर्थ्यं स्यादिति चेत् उच्यते। यद्यपि प्राणमयादि पर्यायत्रयेपि तस्य वाक्यस्य आत्मान्तरविधौ तात्पर्यं तस्यापि
तस्यापि यद्यपि प्रमाणमयादि पर्यायत्रयेपि तस्य वाक्यस्य आत्मान्तरविधौ तात्पर्यं तथापि आनंद आनंदमय पर्याय आत्मेश्वरवचनस्य ईश्वरान्तरनिरास इति तन्निरासे तात्पर्यम्। तस्य आत्मा जीवो वा परमेश्वरः वा इति अग्रे विचार्यते, किन्तु तस्य आत्मा ईश्वरवचनस्य ईश्वरान्तरनिरास इति तन्निरासे तात्पर्यम्। कुत एवं कल्प्यत इति चेत् आत्मान्तरविवक्षायां तस्माद्वा एतस्माद् अन्यो अन्तर आत्मा तत्र प्रतिपादन प्रारंभस्य प्राणमयादिपर्याये चतुष्टये विदर्शनात् इह तस्माद्वा एतस्माद् आनन्दमयाद् अन्यो अन्तर आत्मा ब्रह्म इत्येवं रूप प्रारंभ दर्शनात् च आनंदमय एव आकाशादि कारणभूत आत्मा इति श्रुति तात्पर्य पर्यवसायात् एवं कल्प्यते। इह सिद्धान्तिनः भवनं जी ननु भौमविद्यायाम् आत्मजिज्ञासयोः उपसेदुषे नारदाय नामादिषु उत्तरोत्तरम् अर्थान्तरोपदेशे से नाम किमपि नाम वाक् अस्ति भगवो उत्तरोत्तरो अर्थान्तरोपदेशे अस्ति भगवो नाम्नो भूय इति वाग्भाव नाम्नो भूयसी इत्यादि प्रश्न यदि वाक् प्राण अन्न श्रद्धा इत्यादि क्रमेण भूमापर्यन्तं यत् उत्तरोत्तराणां भूयसी इति पदेन यत् महत्तरत्वं प्रतिपादितम् इत्यादि प्रश्नप्रतिवचनाभ्याम् एव इति शैल्याः ये शैली वर्तते। अत्र अनेन ऋषीणां शैली अनभिज्ञानाम् एव भवति अर्धविक्रमः तात्पर्यनिश्चये तेषां भवति असमञ्जसः। तत्र शैल्याः प्रश्नप्रतिवचनाभ्याम् एव इति शैल्याः प्राणे समापनेऽपि विना एव तादृशे प्रश्नप्रतिवचने एषा तु वा अतिवदति य सत्येन अतिवदति इत्यादिना तदनन्तरं प्रतिपाद्यमाने सत्ये प्राणम् उल्लङ्घ्य आत्मोपदेशपर्यवसानम् अभ्युपगम्यते। इहापि तथा स्यात् इति चेत् विषमो दृष्टान्तः। यथा भूमा ब्राह्मणे भगवो नाम्नो भूय इति वाग्वाव नाम्नो भूयसी वाग् इति तत्र प्राणः अन्नं श्रद्धा क्रतुः श्रद्धा इत्यादि क्रमेण भूमापर्यन्तं यत् उत्तरोत्तरं भूयसी इति प्रश्नवचनं वर्तते तद्वद् इहापि पंचकोश विवेके अन्न प्राण मन और विज्ञानमयादिषु अपि एवं अत्र योजनीयम् इति चेत् इति योजने का बाधा इति वादिनः आशङ्क्यते। यहापि तथा स्यात् इति चेत् विषमो दृष्टान्तः। अच्छा अन्नमयादीनां भूमा ब्राह्मण पठितेन कीदृशं वैषम्यं भूमविद्यायां प्राणोपदेशे नामादिषु अनुक्तस्य अतिवादितस्य उक्त्या तत्पर्यन्तम् एव आत्मोपदेश इति भ्रान्त्या शिष्ये भूयः प्रश्नम् अकुर्वती स्वयमेवाचार्यः ततो अर्थान्तरं सत्यम् उपचिक्षेप इति श्लिष्यते। यथा षष्ठे प्रपाठके भूय एव बहुवो मां विज्ञापयत्विति तद्वद्भूमा ब्राह्मणे नास्ति। तत्र केवलं क्रममात्रं वर्तते। जी क्रमभङ्गी भङ्गायोगात् तस्मादानन्दमयेव सर्वकारणभूते अतः अत्र भूमा ब्राह्मणे यत् अन्नादीनां दृष्टान्तः भूमा ब्राह्मणस्य दृष्टान्तः अत्र विषमः। न तु भूमविद्यायां प्राणोपदेशे नामादिषु अनुक्तस्य अतिवादित्वस्य उक्त्या तत्पर्यन्तस्य आत्मोपदेश इति भ्रान्त्या
शिष्ये भूयः प्रश्नम् अकुर्वति स्वयमेवाचार्यः ततो अर्थान्तरं सति सत्यम् उपचिक्षेप इति श्लिष्यते। यत् उत्तरोत्तरम् आत्मोपदेशे दृष्टायाः शिष्यप्रश्नं विना स्वयमेव प्रवर्तितायाः तस्माद् वा इत्यादि शैल्या नास्ति ब्रह्मणो परित्यागे किञ्चित् कारणम्। न तु तस्यैव एव इत्यादि वाक्यस्य पर्याय चतुष्टयेऽपि अपि अर्थैक्यरूपलाभः कुत्र कारणं स्यादिति चेत् न चरमप्रवृत्तभङ्गी भङ्गभिया प्रथमप्रवृत्तभङ्गी भङ्गायोगात्। चरमप्रवृत्तभङ्गी भङ्गः आनन्दमय, प्रथमप्रवृत्तभङ्गी भङ्गः अन्नमयः। तस्मादानन्दमय एव सर्वकारणभूत आत्मा इति तस्मिन्नानन्दमये श्रुतस्य आत्मशब्दस्य जीवब्रह्मसाधारण्यात् संशयं आह। तत्रैव अग्रे पठ्यतां ननु आत्मशब्दः साधारणोऽपि ब्रह्मविदाप्नोति परम् इति ब्रह्मोपक्रमात् तद्विषयो भवति। निर्गतः अस्मि अस्मि स्वामी शरण न हि जीवस्य ब्रह्मशब्दार्हता अस्ति परिचिन्नत्वात् जीवस्य ब्रह्मशब्दार्हता अस्ति परिच्छिन्न अवा तद्विदः परप्राप्तिरस्ति तन्निष्ठस्य मोक्षोपदेशात्। इति सूत्रे तन्निषेधात्। जीवशब्दस्य ब्रह्म शब्दार्हता नास्ति। जीवस्य परिचिन्नत्वं ब्रह्मणि से व्रीहि प्रत्यौ इत्यनेन ब्रह्मशब्दावोद् व्यापकत्वम् और वर्धमानत्वं भवति ब्रह्मशब्द। जी नवा तद्विदः परमप्राप्तिरस्ति जीवविदः परमप्राप्तिरपि न भवति तन्निष्ठस्य मोक्षोपदेशात् इति सूत्रे तन्निषेधात्। तन्निष्ठस्य तत्पदं ब्रह्मपरम् ब्रह्मसंस्थो अमृतत्वमिति तन्निष्ठस्य ब्रह्मसंस्थस्य मोक्षोपदेशात्। सूत्रे तन्न सत्यज्ञानमनन्तम् इति लक्षणं तत्र अन्वयति। क्व जीवे उच्यते ब्रह्मणः तद्विदो जीवस्य चोपक्रमोऽस्ति तयोरात्मशब्देन कस्य परामर्शो युक्त इति अनवधारणात् संशयः। संशयः किं वर्तते ब्रह्मणः तद्विदः ब्रह्मज्ञस्य जीवस्य उपक्रमः तयोरात्मशब्देन कस्य परामर्शः युक्त इति अनवधारणात् अस्य स्पष्टतया अस्य अवधारणा नास्ति। आत्मशब्देन ब्रह्मणः व्यपदेशः भवति जीवस्य वा व्यपदेशः भवति तो उभयोः तत्र परामर्श कस्य परामर्शः युक्तः अस्य अवधारणायाः अभावात् भवति संशयः। एकः पक्षः जीव इति पूर्वपक्षः तस्माद् तत्र आत्मशब्देन ब्रह्मविद एव परामर्शो युक्तः। आत्मशब्देन ब्रह्मविद् एक ज्ञानी जीवः इति अत्र प्रक्रिया सौकर्याय ज्ञानी जीवः परिकल्प्यते। जी स्वामी जी तेन ब्रह्मविद एव परामर्शो युक्तः। विभक्त्येकरूप्यत्वात् प्रजापतिर्वरुणायां वरुणायाश्वमनयत् स स्वां देवताम् आर्च्छत् इत्यत्र स इत्यनेनैव प्रजापतेः परामर्शः प्रजापतिः वरुणाय अश्वं मानयत् स स्वां देवताम् आर्च्छत। तो अत्र स इति पदेन संशयः भवति। स्वपदं प्रजापतिः वरुणः वा तो स इति पदेन प्रजापतिः अवगम्यते। न च सत्यज्ञानमनन्तं ब्रह्म इति मन्त्रे ब्रह्मापि प्रथमान्तरनिर्दिष्टम् इति वाच्यम्। यो वेद इति विदेः कर्मसमर्पकत्वेन ब्रह्मशब्दस्य द्वितीयान्तत्वात् यो वेद निहितं गुहायां सोष्णुते सर्वान् कामान् सह ब्रह्मणा विपठिता। तो अत्र यो वेद इति विदेः कर्मसमर्पकत्वेन ब्रह्मशब्दस्य द्वितीयान्तत्वात् यो वेद निहितं गुहायां यः ब्रह्माणं वेद यो वेद ब्रह्माणं वेद अतः ब्रह्मशब्दस्य द्वितीयान्तत्वं भवति। न च तत्र विभक्तिव्यत्ययः बहु भवति छन्दसि विभक्तिव्यत्ययः न तत्र सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां
तो निहितम् इत्यनेन द्वितीयान्तं तदन्तविधिना ब्रह्मशब्दे द्वितीया वर्तते इति भङ्ग्या सूच्यते न चानन्दमयवाक्यस्य आत्मशब्दः तस्माद्वा एतस् आत्मना इति कारण्यवाक्यगत आत्मशब्दोपात्तविषयः तत्र नास्ति विभक्त्यैकरूप्यम् इति वाच्यम् तत्र तस्मादित्यनेन प्रकृतिपरामर्शसिद्धा एतस्मादित्यस्य प्रकृतयोः ब्रह्मजीवयोर्मध्ये कस्य परामर्शः कार्यः इत्याकाङ्क्षायां लोकप्रसिद्धस्य जीवस्य ज्ञापनार्थतया तत्रापि आत्मशब्दस्य जीवपरत्वात् एवं च सर्गस्य आदिकाले शरीररहितस्य जीवस्य संकल्पासंभवात् यत् सृष्टत्वं न युज्यत इत्यपि शंका नावकाशं लभते एतावता पूर्वपक्षः चलति ब्रह्मप्राप्तस्य भावं बादरी इत्यधिकरणन्यायेन अशरीरस्यापि संकल्पसंभवात् इति भावः ननु असिद्धोऽत्र जीवधर्मोपलब्धः अभावं बादरी न्याया किं परमाणाम् अतिव्याप्ति यत् भवता आशंक्यते तदत्र असिद्धम् जी न चन्नमयादयः तद्धर्माः तेषां पक्षित्वेन उत्तरोत्तरम् अभ्यन्तरत्वेन च वर्णितानाम् अप्रसिद्धितया जीवधर्मत्वेन ब्रह्मधर्मत्वेन वा निर्धारण असंभवादि इति संदेहः असंभवादि उपरि शिवार्गमणिदीपिका उद्घाट्यते तेषां जीवधर्मत्वम् उपपादयति तथा हि इति अन्नमयस्तावत् शरीरमेव अग्रे अस्मिन् लिख्यते आत्मा शरीरो जीवो वा परमेश्वर वा इति संदेहः अत्र परमेश्वर इति पदेन श्रीकण्ठाचार्यमते ब्रह्मणः एव उपदेशः भवति परमेश्वरः नाम शिवयोरेव ब्रह्म इति व्यपदेशः तो ब्रह्म वा परमेश्वर तत्र अन्यत्र वेदांत प्रक्रियासु मायोपाधि ईश्वरः अविद्योपाधि जीवः इत्यादिवत् अत्र मायोपाधीश्वरः नहीं किंतु ब्रह्म एव तावत् अत्र अभिप्रेतः जी पृथिव्या औषधिभ्योन्नं मन्ना पुरुषः इत्यादिना पंचावयवं शरीरादिकं निरूप्यते ये पंचावयवं सभ्यः किं वर्तते भुजद्वयं शिरः पादौ ब्रह्मपुच्छ प्रतिष्ठा जी अत्र अन्नमयः इति शरीरम् उच्यते प्राणमयः इति तदन्तरवर्ति प्राणः मनोमयः इति तदन्तरवर्ति मनः विज्ञानमयः इति तदन्तरवर्तिनी बुद्धिः आनन्दमयः इति सर्वेषाम् अन्नादीनाम् आश्रयो जीव एव अन्नादीनां क्षयप्रवृत्तिकल्पना समुपासनार्थः तैत्तिरीयोपनिषद् वर्तते तित्तिरी पक्षस्य यथा पूर्वपक्षः सभ्यपक्षः पक्षद्वयम् अर्थात् पुच्छं भवति और पादौ होन्ति शिरः भवति एवं तैत्तिरीयशाखायां यथा माण्डूक्यशाखायां मण्डूकप्रतिन्यायेन तत्र ब्रह्मणप्रतिपादनं क्रियते अत्र तैत्तिरीयशाखीयानां तित्तिरपक्षे शिरः पक्षद्वयम् और पादौ पुच्छम् इति पंचावयव तित्तिरे नाम पक्षिणः कल्पनया पक्षित्वेन तेषां पक्षित्वेन उत्तरोत्तरम् अभ्यन्तरत्वेन वर्णितानाम् अप्रसिद्धतया जीवधर्मत्वेन ब्रह्मधर्मत्वेन वा निर्धारणसंभवादि इति सन्ति ये पक्षित्वं ये पक्षता धर्मः अत्र नास्ति ये पक्षित्वं यदा तित्तिरे नाम पक्षी तित्तिरी देशभाषायां तित्तिरा किं भवति देशभाषायां तित्तरि उच्यते सम्पदा तित्तरि तित्तरि तत्र तैत्तिरीयोपनिषत् इति रीत्या तित्तिर पक्षिणः
पंचावयवत्वात् पंचावयवेन अन्नमयादीनां कल्पना क्रियते। जी। तीतर इति देशभाषा तीतर। स्वामीचरणः अशरीरस्यापि सङ्कल्पसम्भवादिति भावः अस्मिन् अभावं बादरी इत्यधिकरण्येन अस्मिन् अधिकरणे कोऽपि तस्मादानन्दमयस्य शरीरादिजीवधर्मसम्बन्धो असिद्धः इत्याशङ्क्याः अन्नादीनाम् इति प्राणमयादिपर्यायेषु अन्योन्तर आत्मा इति भेदव्यपदेशात् एभ्यः विलक्षण अन्यत्वं वैलक्षण्येऽपि अर्थे अन्यः इति पदम् प्रयुज्यते। ब्रह्मानेकत्वाभावात् अन्नमयादयः शरीरादिकोशा एव। एतेषु ब्रह्म शब्दः त्वन्नसमृद्ध्यादिफलक ब्रह्म दृष्टिविधानार्थः विध्युपास्ति क्रियान्वयादिति भावः। ननु अन्नमयादिपासनानाम् अन्नसमृद्ध्यादिः फलम् उक्तं नानन्नमयोपासनस्य। तथा अन्नमयस्य उपासनाय अन्नवानन्नादो भवति भाति च तपसा यशसा श्रियः। अन्नवान् अन्नादो भवति। तत्र अन्नात् अस्य फलं किं प्रोक्तम्? अन्नादय विरुद्धिः। तस्मादेवं विद् न अन्नं परिचक्षित भेदविविदेशात् ब्रह्मानेकत्वाभावात् अन्नमयादः शरीरादिकोशा एव। ब्रह्म नो चेत् तत्तत् अन्नमयादिषु अवच्छिन्नः ब्रह्मणा नानात्वम् एव तावत् प्रयुज्येत्। न च ब्रह्मणि अन्नमयादिको शब्दोक्त शरीरसम्बन्धः अनुपपत्ति। न हि अत्र शरीरादीनाम् आनन्दमयेन उपकरणोपकरणी भावसम्बन्धः उक्तः, किन्तु बाह्याभ्यन्तरभावसम्बन्धः। स तु जीवेनैव हृदयस्थितेन ब्रह्मणि सम्भवति। अत एव स्थूलारन्धति न्यायाद् अन्नमयादिक्रमेण अवतारणम् अपि ब्रह्मणि सम्भवति। अन्यथां भृगुवल्यां का गतिः? तो अन्नमयादिक्रमेण बुद्धि अवतारणम् अपि ब्रह्मणि सम्पद्यते। अग्रे पठ्यताम् अन्नमयादीनां का गतिः। अच्छा, स्वामीचरणः एका जिज्ञासा वर्तते। अन्यथा भृगुवल्यां का गतिः? तत्र हि यतो वा इमानि भूतानि जायन्त इति जगज्जन्मादिकारणं ब्रह्म प्रस्तुतम्। जगज्जन्मादिकारणं प्रस्तुत्य ब्रह्म इति व्यजानादित्यादि अन्नमय प्राणमयमनोविज्ञानेषु ब्रह्मबुद्ध्यवतारक्रमेण आनन्दे ब्रह्मबुद्धिः प्रतिष्ठापिता। न च तत्रापि आनन्दो जीव इति वक्तुं शक्यम्। अधीहि भगवो ब्रह्मेति तद्विजिज्ञासस्व तद्ब्रह्मेति आनन्दो ब्रह्मेति व्यजानात् इत्यादि मध्यान्त परामर्शेन अन्नादिषु ब्रह्मबुद्ध्यवतारेण तस्य ब्रह्मत्वावधारणा। ये कः आसीत् तस्य ब्रह्मत्वावधारणम् इति यावत् पूर्वपक्षः। तत्र पूर्वपक्षः उत्तरपक्षः सिद्धान्तः इति सम्यक् ऊहनीयं, नो चेत् सर्वत्र आमा एव स्यात्। पूर्वपक्षेऽपि साधु साधु, उत्तरपक्षेऽपि साधु साधु। कथं जी? जी स्वामीचरण। शिवम मणि उपाध्याय जी, शिवम मणि त्रिपाठी जी। जी स्वामीचरण। मम ध्वनिः न आयाति वा स्वामीचरणः? तत्र इष्टवस्तुदर्शनलाभ तदुपयोगप्रयुक्ताः सुखविशेषा प्रियमोदप्रमोदाः। यावत् तृप्तिविषयभोगानन्तरं निवृत्तेः विषयसम्पर्के तृप्तिरूपतयानुवर्तमानं सुखम् आनन्दः। तेषाम् आनन्दमयं प्रति शिरस्त्वादीनां निरूप्यमानानां तत्सम्बन्धः कश्चित् सम्बन्धो वक्तव्यः। तेषां च जीवेन भोक्तृभोक्तव्यसम्बन्धः प्रसिद्धतरः। आनन्दभोक्तथा प्राज्ञः इत्यादिवत् तत्र वर्तते। प्रसिद्धतरः न च प्रसिद्धसम्बन्धग्रहणस्थले अपि अप्रसिद्धतस्य ग्रहणं कार्यम्।
यत्र सम्बन्धाः प्रसिद्धतराः प्रसिद्धतमाः प्रसिद्धाः इति सम्बन्धेषु बहुषु प्राप्तेषु किं क्रियते? अप्रसिद्धस्तु तु कथमपि ग्रहणं न भवति। ननु अन्नमयाद्या न शरीरप्राणमनोबुद्धयः किन्तु परब्रह्मण अच्छा किं इदानीं श्रूयते? जी अस्माकं ध्वनिः तत्र न गच्छति एवं प्रतीयते स्वामी। अच्छा अच्छा जाता जाता इदानीं तस्य काचित् बाधा आगता अस्मिन् एक्स्टर्नल् हेड्फोन् इत्यस्मिन्। जी स्वामी प्रणाम। तु अत्र अप्रसिद्ध तेषां च जीवेन भोक्तृभोग्यसम्बन्धः प्रसिद्धतरः। आनन्दमयादीनां जीवेन भोक्तृभोग्यसम्बन्धः प्रसिद्धः न च प्रसिद्धसम्बन्धग्रहणे सति उयताम् अप्रसिद्ध तस्य ग्रहणं न कार्यं ननु अन्नमयाद्या न शरीरप्राणमनोबुद्धयः किन्तु परब्रह्मण एव शरीरादिकोशान्तर्गताः स्थूलसूक्ष्मादि प्रकाराः रूपभेदाः अन्नमयादिपर्यायेषु योन्नं ब्रह्मोपासते ये प्राणं ब्रह्मोपासते आनन्दं ब्रह्मणो विद्वान् विज्ञानं ब्रह्म चेद्वेद इति ब्रह्मशब्द आम्नात् ब्रह्मशब्द आम्नानात् तस्मादानन्दमयस्य शरीरादिजीवधर्मसम्बन्धो असिद्ध इत्याशङ्क्याः अन्नादीनाम् इति। तो प्राणमयादिपर्यायेषु अन्यो अन्नकर आत्मा इति भेदव्यपदेशात् ब्रह्मत्व ब्रह्म अनेकत्वाभावात् अन्नमयादयः शरीरकोशा एव एतेषु ब्रह्मशब्दस्तु अन्नसमृद्ध्यादिफलक ब्रह्मदृष्टिविधानार्थः विध्युपास्ति क्रियान्वयात् इति भावः। ननु अन्नमयादि उपासनानाम् अन्नसमृद्ध्यादिफलम् उक्तं नानन्दमयोपासनस्य प्रति कोशस्य उपासनया तत्तत्फलं प्रोक्तम् अतः तदुपासनस्य ब्रह्मविदाप्नोति परम् इत्यनेनैव फलम् उक्तम् इति श्रुति अभिप्राय अवगमात् वेद्यत्वेन उपक्रान्तं ब्रह्म आनन्दमय एव इत्यवसीयते न च ब्रह्मणि आनन्दमयादि शब्दोक्त शरीरादि संबन्धान् उपपत्तिः न हि यत्र शरीरादीनाम् आनन्दमयेन उपकरणोपकरणि भाव संबंध उक्तः किन्तु बाह्याभ्यंतर भाव संबंध शरीरादीनाम् आनन्दमयेन उपकरण उपकरणी भाव संबंधः न उक्तम् किन्तु बाह्यांतर भाव संबंधः अन्य आत्मा अंतरः तत्र बाह्याभ्यंतर भावः अत्र अभिप्रेतम् न तु जीवेन स तु जीवेनैव हृदयस्थितेन ब्रह्मणि सम्भवति सर्वान्तरतमः भवति जीवः हृदयस्थितः जीवः एभ्यः सर्वेभ्यः अत्र सर्वान्तरतमः अत एव स्थूलारुन्धति न्यायात् अन्नमयादिक्रमेण बुद्ध्यवतारणम् अपि ब्रह्मणि सम्भवति अन्यथा भृगुवल्यां का गतिः तत्र हि यतोवायमानि कुत्र भृगुवल्याम् आनन्द तत्र एकस्तु एतावता आनन्दबली इत्येनम् अधिकृत्य अस्य अन्नमयादीनां विवेचनं जातम् अत्र बुद्ध्यवतारणम् अपि ब्रह्मणि सम्भवति स्थूला अन्नमयादिक्रमेण अन्नमयम् आत्मानम् उपसङ्क्रामते इत्यादिरीत्या एतान् व्यावृत्य एभ्यः अतीतः भवति ब्रह्म आत्मा वा इति सम्भवति नो चेत् भृगुवल्यां यतो वायमानि भूतानि जायन्ते इति जगज्जनवादि हेतु कारणं ब्रह्म प्रस्तुत्य अन्नं ब्रह्मेति व्यजानात् इत्यादिना अन्नप्राणमनोविज्ञानेषु ब्रह्मबुद्ध्यवतारणक्रमेण आनन्दे बुद्धि प्रतिष्ठापिता एकैकस्मिन् कोशे तत्र ब्रह्मबुद्ध्यवतारणक्रमेण आनन्दे ब्रह्मणि ब्रह्मबुद्धि प्रतिष्ठापिता न च तत्रापि आनन्दो जीव इति वक्तुं शक्यम् अधीहि भगवो ब्रह्मेति तद्विजिज्ञासस्व तद् ब्रह्मेति आनन्दो ब्रह्मेति विजानात् इत्यादि मध्यांतरपरामर्शेन अन्नादिषु ब्रह्मबुद्ध्यवतारेण तस्य ब्रह्मत्वावधारणा स्यादेतत् भृगुवल्याम् अन्नादिषु मयट प्रत्ययाभावात् आधिदैविक समष्टिशरीरप्राणमनोविज्ञानेषु ब्रह्मशरीरत्वेन प्रसिद्धेषु ब्रह्मबुद्ध्यवतारण अवतारणक्रमेण आनन्दे ब्रह्मबुद्धिः प्रतिष्ठापिता इति युक्तम् आनन्दस्य ब्रह्मत्वम्
तो ये अत्र आनन्दस्य ब्रह्मत्वम् आनन्दमयस्य जीवत्वम् इति पक्षद्वयं प्राप्यते। सिद्धान्ते अस्मदादीनां सिद्धान्ते तु अमुख्यत्वम् एव। अस्य विचारः श्वः भविष्यति। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्थावः। सारा देहल्यां वर्तते, देहल्यां सन्ति ऋषभ ऋषभ शर्मा जी। जी स्वामिनः प्रणमामि। भवतां वयस्यापि देहल्यां भ्राता देहल्यामेव वर्तते। एवं समीचीनं। श्वः यदि समयः मिलति चेत् आगम्यतां पूजायां साहाय्यं क्रियते वदादित्य। आगन्तुं शक्यते? जी स्वामिनः अच्छा गौरव प्रणमामि। नारायण। अच्छा जी नारायण। प्रणम्यन्ते स्वामी चरणम्।